नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च संस्कृतवार्ताः श्रोतुं प्रति वार्ताः श्रूयन्ताम्। प्रधानमंत्री स्वनिधीनां ऋण प्रदान नवदेहली जवाहरलाल नेहरू क्रीडांगणे प्रधानी लक्षाधिक मार्गस्थ आपणिकेभ्यः प्रधानी मोदी स्वनिधि योजनायां फलानुभविभ्यः ऋणं प्रदास्यति। प्रधानी देहल्याः मेट्रो योजनायाः चतुर्थ घट्टस्य उपकक्षयोः शंकुस्थापनाम् अकरोत्। तेषु लजपत नगरात् साकेत जी ब्लॉक उपकक्ष तथा इंद्रलोकात् इंद्रप्रस्थोपकक्षं प्रति एतस्य दैर्घ्यं 20 किलोमीटर मितं भवति। प्रस्तावितोपकक्षाणां सम्पर्कः प्रवृद्धेः तथा संचारे सुगमः भवति। प्रिय श्रोतारः, अग्रे पठामः। मोदिर्जेष्यति वाशिंगटन भारतस्य प्रधानी मोदी तृतीयवारं प्रधानमंत्री भविष्यति इति अमेरिका रिपब्लिकन सांसदः कार्मिक विश्वासं प्राकटयत्। पीटीआई संदर्शने भाषमाणः कार्मिक मोदी 70% जनप्रियो वर्तते। स्वस्य प्रधानिनो अवधौ प्रतिवर्षं भारतस्य आर्थिक स्थितिं 4%तः 8% पर्यन्तं वर्धने प्रामाणिकं प्रयत्नं कुर्वन् अस्ति। तेन सह भोजनकूटे अहमपि भागे आसम्। तस्य व्यवहारे दृष्टे सः पुनरपि निश्चयेन प्रधानी भविष्यति इति अकथयत्। बेलगावी मूलीयः अमेरिकन सांसदः ठाणेदारः प्रधानिनो मोदेः अवधौ भारतस्य आर्थिकता 10 स्थानात् 5 स्थानम् अकूर्दत् इति उक्त्वा प्रधानिनं प्राशंसत्। प्रिय श्रोतारः, अग्रे सरामः। 40तम प्रशस्ति प्राप्तो मुंबई गणः। मुंबई अद्भुतं न घटते चेत् मुंबई गणः 40तम वारं रणजी विजेता इति कथनं परित्यक्तुं न शक्यते। रणजी ट्रॉफी नामक वल्लकन्दुक क्रीडायाः अन्तिम स्पर्धायां मुंबई गणः विदर्भ गणं विरुध्य स्वपारम्यं प्रादर्शयत् इति प्रशस्तेः विजये दृढं पदं न्यधात्। विदर्भगणस्य विजयाय आहत्य 38+50 धावनानां लक्ष्यं दत्तवान्। मुंबई गणः सुलभतया स्पर्धायाः विजये कातरौ स्तः। मुंबई गणेन दत्तम् असाध्यं लक्ष्यं साधयितुं प्रवृत्तः विदर्भगणः तृतीयदिनान्ते द्वितमे इन्निंग्स मध्ये स्तोभ नष्टं विना 10 धावनानि समग्रणात्। स्पर्धा इतोपि दिनद्वयं भविष्यति। विदर्भगणस्य विजयाय 28+50 धावनानाम् आवश्यकता वर्तते। स्पर्धा समाना चेत् मुंबई गणः इन्निंग्स मध्ये अग्रे वर्तते इति रणजी ट्रॉफी प्राप्स्यति। प्रिय श्रोतारः, अग्रे सरामः। सेमीकंडक्टर भारतं प्रथमं। गुजरात भारत राष्ट्रं सेमीकंडक्टर वलये पात्रं वक्ष्यति। केषुचित् दिनेषु एव क्षेत्रेषु भारतं जागतिक नायको भविष्यति इति प्रधानी मोदी विश्वासं प्राकटयत्। गुजरात प्रान्ते 2, अस्सां प्रान्ते च एकं सेमीकंडक्टर निर्माण घटकेभ्यः शंकुस्थापनां कृत्वा प्रधानी सामित प्रवाह आवश्यकतां भारतं 60+ वर्षे एव अजानात्। परं तदानीन्तनः सर्वकारः दारिद्र्यं पुरतः कृत्वा योजनां कार्यान्वयनं न करोत्। वयं वर्षद्वयपूर्वं सामित प्रवाहक योजनायाः संकल्पं कृत्वा कार्यम् आरभ्य अद्य
1.15 लक्ष कोटिमूल्ययुतेभ्यः निर्माणघटकेभ्यः शङ्कुस्थापनां कृतवन्तः। एतेन सर्वकारः संकल्पितं कार्यं कृत्वा प्रादर्शयत्। इतः परं भारतं सामित प्रवाहक वलये स्वावलम्बी भविष्यति इति अवदत्। सामित प्रवाहक घटकेभ्यः युवजनता अधिकप्रमाणेन उद्योगं प्राप्स्यति। भारतम् एतावता चरदूरवाणी साधन निर्माणे स्टार्टअप द्वारा च जागतिक स्तरे तृतीय स्थाने च वर्तते। प्रिय श्रोतारः, अग्रेसर एकैव योजना क्षिपणिद्वयं नवदले चन्द्रोपरि विद्यमानां शिलाभूमिं प्रति आनयनस्य उद्देश्ययुतायै महत्वाकांक्षिणे योजनायै भारतीय बाह्याकाश संशोधना संस्था क्षिपणिद्वयस्य उपयोगं करिष्यति। एकस्यैव योजनायै क्षिपणिद्वयस्य उपयोगः इसरो इतिहास एव आद्यः इति ज्ञायते। चन्द्रयान 4 योजनायाम् इसरो प्रत्येकं क्षिपणिद्वयस्य उपयोगं करिष्यति। अत्यन्तं भारयुतस्य उपग्रहस्य नेत्रे LVM-3 इसरो क्षिपणि मध्ये अन्यतमां ASLV क्षिपणि प्रत्येकं दिनद्वये उड्डयनं करिष्यति। एषा अग्रेसरामः। एषा योजना यशः प्राप्नोति चेत् चन्द्रान्यादर्शं भूमिम् आनीतवान् चतुर्थो देशः भारतं भविष्यति। एतावता पूर्वं रष्या, अमेरिका, चीना अस्मिन् साहसे यशः प्राप्नुवन्। एतत् पूर्वतनासु त्रिवारं चन्द्रयान योजनासु द्वित्रि मॉड्यूल्स् भविष्यन्ति। द्वित्रि मॉड्यूल्स् भवन्ति स्म, परं चन्द्रयान 4 आहत्य 5 संख्यया बाह्याकाश मॉड्यूल्स् युक्तं भविष्यति। तानि तु प्रोपल्सन मॉड्यूल, डिलैंडर मॉड्यूल, असेंडर मॉड्यूल, ट्रांसफर मॉड्यूल, री-एंट्री मॉड्यूल च। इसरो अध्यक्ष एस सोमनाथ एतत् योजना विषये वृत्तं व्यतरत्। प्रिय श्रोतारः, अग्रे सरामः। एक रूप नागरिक संहिता कार्यपथे नवदेहली गत निर्वाचनात् पूर्वं भाजपक्षः यदि भाजपक्षः विजयं प्राप्स्यति तर्हि भारत राष्ट्र एक रूप नागरिक संहितां कार्यपथे आनयिष्यामः इति घोषितवान्। 19-द्विसहस्रतमे वर्षे निर्वाचनानन्तरं भारतीय पौरत्व नियमाय 1944 परिवर्तनम् आनेतुं पौरत्व परिष्करण नियम 16-द्विसहस्रतमे संसदीय अनुमोदनं प्राप्नोत्। प्रिय श्रोतारः, अग्रे सरामः। 19-द्विसहस्रतम वर्षस्य डिसेम्बर 10 दिनाङ्के लोकसभायां 11 दिनाङ्के राज्यसभायां च नियमोऽयम् अनुमतिम् अलभत। 19-द्विसहस्रतम वर्षस्य डिसेम्बर 12 दिनाङ्के राष्ट्रपतेः हस्ताङ्कने प्राप्ते भारतीय पौरत्व नियमो भूत्वा परिवर्तनं प्राप्नोत्। त्रयोविंशत्युत्तर-द्विसहस्रतम वर्षस्य मार्च 11 दिनाङ्के सोमवासरे केन्द्र सर्वकारे पौरत्व न्यायं कार्यपथे समानेतुम् अधिसूचनां प्राकाशयत्। एवं भाजपक्ष निर्वाचनात् पूर्वं घोषितम् आश्वासनाम् अपालयत्। प्रिय श्रोतारः, अग्रे सरामः। पक्षत्यागाय कथनं यवतमाल भारतीय जनता पक्षं त्यजतु इति मुहुः एकवारं शिवसेना पक्षस्य उद्धव ठाकरे वर्य भारतीय जनता पक्षस्य सचिवं नितिन गडकरी अकथयत् यदि पक्षं सः त्यजति तर्हि अग्रिमे लोकसभा निर्वाचने तस्य विजयं नूनं वयं साधयामः इत्यपि सः विश्वासम् अजनयत्। पूर्व महाराष्ट्र राज्यस्य यवतमाल मंडले समावेशम् उद्दिश्य स अभाषत। भ्रष्टाचारस्य आरोपे भारतीय जनता पक्षेणैव टीका भाजनीभूता। कांग्रेस पक्षस्य भूतपूर्व नायकः कृपाशंकर सिंहः सम्प्रति भारतीय जनता पक्षं प्रविश्य अभ्यर्थी स्थानं प्राप्तवान् अस्ति। अमुं विचारम् अहं गडकरी दिनद्वयात् प्रागेव अवदम्।
यदि अपमानः जायमानः अस्ति तर्हि कक्षं त्यक्त्वा महाविकासघाड्या मैत्रीकूटम् महाविकासाघाड्या मैत्रीकूटं प्रविशतु। भवतः जयः निश्चितः अस्ति। यदि अस्माकं सर्वकारः अधिकारं लप्स्यते तर्हि भवते सचिवस्थानम् अपि दास्यते इत्यपि अहम् अकथयत्। निर्वाचनं लक्ष्यीकृत्य एव पौरत्वपरिष्कारविधेयकम् अनुष्ठापितमस्ति। धर्मद्वेषम् आनेतुं संविधानपरिष्कारे भारतीयजनतापक्षः प्रयत्नरतः अस्ति इति ठाकरे वर्यः। श्रोतारः अग्रे सरामः। वृत्तिपराः अपेक्षिताः वाशिंग्टन अमेरिका देशाय अर्हाणां भारतीय वृत्तिपराणाम् अपेक्षा वर्तते इति अमेरिका देशस्य प्रभावी सांसदः अब्रवीत्। प्रतिवत्सरम् अमेरिका देशस्य पौरत्वपत्र वितरण संख्या केवलं 7%। अतः अनेके भारतात् आगताः कुशलाः वृत्तिपराः निराशाः सन्ति। ते दशाधिकवत्सरपर्यन्तं पौरत्वपत्रप्राप्तये निरीक्षरन्। अतः इयं नीतिः अपनीता इति अपि सः आगृह्णात्। स्ववाचमनुवर्तयन् सः उद्योगार्थं भारतीयानाम् अमेरिकादेशं प्रत्यागमनं तु अवश्यं भावेत्। यतः अमेरिकादेशः अत्र कार्यकरणार्हान् उन्नतकौशलयुतान् च विदेशीयान् अवलम्बते। जगतः विविध देशेभ्यः आगतानां बुद्धिमत्तया अमेरिका देशाय धत्ते। अतः अमेरिका देशः एधते। अतः तेभ्यः पौरत्वदानम् अस्माकं देशाय अभितं। भारतदेशः न केवलं विशालः किन्तु कुशलनागरिकयुतश्च। अतः पौरत्वदाननीतिः भारतीयेभ्यः समस्यां जनयति। अस्माकम् आर्थिकता संवर्धने भारतीय मानव सम्पन्मूलं प्रमुखं पात्रं निर्वहति। अतः यदि वयं तत् सम्यक्तया नोपयुज्महे तर्हि मूर्खाः भवामः। प्रिय श्रोतारः अग्रे सरामः। मैत्रीं भजत कल्याणे। अमेरिका विद्यार्थीषु मैत्र्याः उदयो भूत्वा सर्वे एकमिति भावना उत्पद्यते। एवं अमेरिकायां महाविद्यालये एकस्मिन् सुरक्षा सहायकः जेम्स तथा छात्राणां मध्ये स्नेहोदय सञ्जातः। एतद्भूमिकायां ज्ञातं जेम्स 11 वर्षतः नाइजीरिया देशे विद्यमानं स्वकुटुम्बं धनाभावात् न मिलत् इति। अतः सुहृच्छात्रा समूह निधि संग्रह द्वारा 21 लक्ष रूप्यकाणां संग्रहं कृत्वा जेम्स कृते प्रायच्छत्। जेम्स सबाष्पं धन्यवादान् समार्पयत्। प्रिय श्रोतारः अद्यतनीय वार्ता अत्रैव समाप्यते। मिलामः पुनः अभिनव वार्ताभिः सह। नमः संस्कृताय। साथियों, पहली बार आप इस चैनल को देख रहे हो तो सब्सक्राइब करेंगे, बेल आइकन बटन को ऑन करेंगे मित्रों, और प्रतिदिन आप संस्कृत में समाचार सुनेंगे। नमः संस्कृत।